ओम कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ प्रथमोऽध्यायः। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययोराज्ञां च भयवंश्यानां चरितं परमाद्भुतं यदोश्च धर्मशीलस्य नितरां मुनिषत्तमः तत्रांशेनावतीर्णस्य विष्णुर्वीर्याणि संसनः अवतीर्य यदुर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात् निवृत्ततर्षैरुपगीयमानात् भवौ सधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात् पितामहा मे समरे देवव्रताद्यातिरथस्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्म यत्प्लवाः द्रोण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गतात चक्रो मातुश्च मेजः शरणं गतायाः वीर्याणि तस्याखिलदेहभाजा मन्तर्बहिः पुरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च माया मनुष्यस्य वदस्व विद्वन् रोहिण्यास्तनयः प्रोक्तो रामः संकर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना कस्मान् मुकुन्दो भगवान् पितुर्गेहात् ब्रजं गतः क्व वाशं ज्ञातिभिः सार्धं कृतवान् सात्वतां पति ब्रजे वसन् किमकरोन् मधुपुर्जां च केशवः भ्रातरं चावधित कंसं मातुरद्धातदर्हणम् देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुर्यां सहावात्सीत् पत्न्यः कत्यभवन् प्रभो एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्धधानाय विस्तृतं नैषाति दुःसहा छुन्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतं सूतोवाच एवं निशम्य भृगुनन्दन साधुवादं वैयासकिः स भगवानथ विष्णुरातं प्रत्यर्च्य कृष्णचरितं कलिकल्मषगणं व्याहर्तुमारभत भागवत प्रधानः। श्रीशुकोवाच सम्यक् व्यवसिता बुद्धिस्तव राजर्षि सत्तमा वासुदेव कथायां ते यज्जाता नैष्ठिकी रतिः वासुदेव कथा प्रश्नः पुरुषांस्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोत्रिंस्तत्पादसलिलं यथा भूमिर्दृप्त नृपव्याज दैत्यानीकशतायुते आक्रान्ता भूरि भारेण ब्रह्माणं शरणं ययो गौरभूत्वाश्रुमुखी खिन्ना क्रन्दन्ति करुणं विभो उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत ब्रह्मा तदुपधार्याथ सह देवैस्तया सह जगाम स त्रिनयनस्थिरं क्षीरपयोनिधे तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः गिरं समाधौ गगने समीरितां निशम्य वेदास्त्रिदशानुवाचः गां पौरुषीं मे शृणुतामरः पुनर्विधीयतामासु तथैव माचिरं पुरैव पुंसावधृतो धराज्वरो भवद्भिरंसिर्जदुषुपजन्यतां सजावदुर्व्याभरमीश्वरेश्वर स्वकालशक्त्या क्षपयंश्चरेद्भुवि वसुदेव गृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः वासुदेव कलानन्तः सहस्रवदनः स्वराट् अग्रतो भविता देवो हरिः प्रियचिकीर्षया विष्णुर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुनांसेन कार्यार्थे संभविष्यति। श्रीशुकोवाच इत्यादिस्यामर्गणान् प्रजापतिपतिर्विभुवाश्वस्य च महिमगिरिभिः स्वधाम परमं ययो शूरसेनो यदुपतिर्मथुरामावसन् पुरीं मथुरान् शूरसेनान् स विषयान् बुभुजे पुरा राजधानी ततः साभूत् सर्वयादव भूभुजां मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु कर्हि चिच्छौरिर्वसुदेवः कृतोद्भवः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत् उग्रसेन सुतः कंसः स्वसुः प्रियचिकीर्षया रश्मिनयानां जग्राह रोक्मैरथसतेर्वृतः चतुःशतं पारिबर्हं गजानां हेममालिनाम् अश्वानाम् अयुतं सार्धं रथानां च 63 दासीनां सुकुमारीणां 200 समलङ्कृते दुहित्रे देवकः प्रादाद्याने दुहित्रिवत्सलः शङ्खतूर्जमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाणप्रक्रमे तावद्वरवध्वोः सुमङ्गलम् पथि प्रग्रहिणं कंसमाभास्याः शरीरवाक् अस्यास्त्वामष्टमो गर्भो हन्तायां वहसे बुध इत्युक्त्वा सः खलपापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणिः कचिग्रहीत तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच श्लाघनीयगुणः सूरैर्भवान् भोज यशस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्माः पर्वणि
मृत्युर्जन्मवतां वीर देहेन सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देहि कर्मानुगो वसः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः व्रजंस्तिष्ठन् पदैकेन जथैवैकेन गच्छति यथा तृण जलुकैवं देहि कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानु चिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृति यतो यतो धावति दैवचोदितं मनोविकारात्मकमाप पंचसु गुणेषु माया रचितेषु देह्यसो प्रपद्यमानः स तेन जायते ज्योतिर्जथैर्बोधक पार्थिवे स्वदः समीरवेगानुगतं विभाव्यते एवं स्वमाया रचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यते तस्मान्न कस्यचित् द्रोहमाचरेत् स तथाविद आत्मनः क्षेममन्विच्छन् द्रोग्दुर्भय परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीमिमां त्वं दीनवत्सलः श्रीशुकोवाच एवं ससामभिर्भेदैर्बोध्यमानोऽपि दारुण न न्यवर्तत कौरव्य पुरुषादाननुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभि प्राप्तं कालं प्रतिव्योढुमिदं तत्रान्वपद्यत मृत्युर्बुद्धिमतापोह्यो यावद्बुद्धिबलोदयं यद्यसो न निवर्तेत नापराधोऽस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमाम् सुता में यदि जायेरन मृत्युर्वा न म्रियेत चेत विपर्ययो वाक्यं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृत्तः पुनरापतेत अग्निर्यथा दारुवियोगयोगयोरदृष्टतोऽन्यन्न निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्य शरीर संयोग वियोग हेतु एवं विमृश्य तं पापं यावदात्मनिदर्शनं पूजयामास वै शौरिर्बहुमान पुरःसरं प्रसन्नवदनं भोजो निशंसं निरपत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत् वसुदेव उवाच न ह्यस्यास्ते भयं सौम्य यद्भागाः शरीरिणी पुत्रान् समर्पयिष्यस्या यतस्ते भयमुत्थितं शिशुकोवाच श्वशुरवधान्निवृत्ते कंसस्तद्वाक्यसारभित् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम् अथ कालोपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुवे चाष्टौ कन्यां चैवानुवत्सरं कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण स्वनृतादतिभिर्बलः किं दुस्सहं नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदर्यानां दुस्त्यजं किं हृतात्मनां दृष्ट्वा समत्वं तच्छौरे सत्ये चैव व्यवस्थितिं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारोऽयं न ह्यस्मादस्ति मे भयम् अष्टमाद्युवयोर्गर्भान् मृत्युर्मे विहितः किल तथेति सुतमादाय ययामानकदुन्दुभिः नाभ्यनन्दत् तद्वाक्यमस्तो विदितात्मनः नन्दाद्याजे व्रजे गोपा जास्यामीशं च योषितः विष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः एतत् कंसाय भगवान् छशंसाभ्येत्य नारद भूमिर्भारायमानानां दैत्यानां च वधोद्यमं ऋषेर्विनिर्गमे कंसो यदुन्मत्वासुरान् इति देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा घ्नन्ति ह्यसुत्रिपो लुब्धा राजानः प्रायसो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुभिः व्यरुध्यत उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बुभुजे सुरसेनान् महाबलः इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारोपक्रमे प्रथमः ओं श्रीकृष्णार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुकोवाच प्रलम्ब बकचानूर तृणावर्त महासने मुष्टिकारिष्ट द्विविध पूतनाकेसि धेनुकैः अन्यैश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलिमागध संश्रय ते पीडिता निविविशुः कुरु पञ्चालकेकयान् साल्वान् विदर्भान् निषधान् विदेहान् कोसलान् अपि एके तमनुरुन्धाना ज्ञात्यः पर्युपासते हतेषु षट्सु बालेषु देवक्या अग्रसेनिना सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः भगवानपि विश्वात्मा विदित्वा कंसजं भयम् यदूनां निजनाथानां योगमायां समादिशत् गच्छ देवी व्रजं भद्रे गोपगोपीभिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्याश्च कंससंविघ्ना विवरेषु वसन्ति हि देवक्या जठरे गर्भं शेषाख्यं धाम मामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशय अथाह मंसभागेन देवक्याः पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्या
लक्ष्म्यां भविष्यसि। अर्चिष्यन्ति मनुष्यास्त्वां सर्वकामवरेश्वरीं धूपोपहार बलिभिः सर्वकामवरप्रदां। नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणी शानी शारदेत्यम्बिकेति च। गर्भसंकर्षणात् तं वै प्राहुः संकर्षणं भुवि रामेति लोकरमणात् बलं बलवदुच्छयात् सन्दिष्टेवं भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गां गता तत्तथा करोत्। गर्भे प्रणीते देवाख्या रोहिणीं योगनिद्रया अहो विसंसृतो गर्भ इति पौरा विचुक्रुषु। भगवानपि विश्वात्मा भक्तानाम् अभयङ्करः अविवेशांसभागेन मन आनकदुन्दुभे स बिभ्रत् पौरुषं धाम भ्राजमानो यथा रविः दुरासतोति दुर्धर्षो भूतानां सम्बभूवः। ततो जगन्मङ्गलमच्युतांसं समाहितं सूरसुतेन देवी दधार सर्वात्मकमात्मभूतं काष्ठाजथानन्दकरं मनस्तः। सा देवकी सर्वजगन्निवास निवासभूता नितरां नरे जे भोजेन्द्रगेहेऽग्निशिखे वरुद्धा। सरस्वती ज्ञानखले यथा सती तां वीक्ष्य कंसः प्रभयाजितान्तरां विरोचयन्तीं भवनं शुचिस्मिताम्। आहैष मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमीदृशि। किमद्य तस्मिन् करणीयमासु मे यदर्थतन्त्रो न विहन्ति विक्रमं। श्रेयः श्वशुर्गुरुमत्यावधोऽयं यशः श्रियं हन्त्यनुकालमायुः। स एव जीवन खलु सम्परेतो वर्तेत ज्योत्यन्तनिशंसितेन देहे मृते तं मनुजः सपन्ति गन्ता तमोन्धं तनुमानिनो ध्रुवम् इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभो। आस्ते प्रतीक्षंस्तज्जन्म हरिर्वैरानुबन्धकृत आसीनः संविशंस्तिष्ठन् भुञ्जानः पर्यटन् महिं। चिन्तयानो ऋषिकेशमपश्यत् तन्मयं जगत् ब्रह्मा भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः शाकं गिरिभिर्वृषणमैडयन्। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। एकायनोषो द्विफलस्त्रिमूलश्चतुरसः पञ्चविधः षडात्मा सप्तत्वगष्टविटपो नवाक्षो दशच्छदी द्विखगो ह्यादिवृक्षः। त्वमेक एवास्य सतः प्रसूतिस्त्वं सन्निधानं त्वमनुग्रहश्च। तन्मायया संवृतचेतसस्त्वां पश्यन्ति नानान विपश्चितो जे बिभर्षि रूपाण्यवबोधात्मा क्षेमाय लोकस्य चराचरस्य। सत्वोपपन्नानि सुखावहानि शतामभद्राणि मुहुखलानां त्वज्जम्बुजाक्षाखिलसत्त्वधाम्नि समाधिनावेशितचेतसैके। त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धिं स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवार्णवं भीममदभ्रसौहृदा भवत्पदाम्भोरुहुनावमत्र ते निधाय यातः सदनुग्रहो भवान् जेन्येरविन्दाक्ष विमुक्तमानिनस्त्वज्जस्तभावादविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यधोनादृतयुष्मदङ्घ्रयः। तवा न ते माधव तथा न ते माधव तावकाः क्वचित् भ्रस्यन्ति मार्गा त्वयि बद्ध सौहृदा त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानि कपमूर्धसु प्रभो। सत्वं विशुद्धं श्रयते भवान् स्थितो शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोग तपः समाधिभिस्तवार्हनं येन जनः समीहते। सत्वं न चेद्धातरिदं निजं भवेद् विज्ञानमज्ञानभिदापमार्जनं गुणप्रकाशैरनुमीयते भवान् प्रकाशते जस्य च केन वा गुणः न नामरूपे गुणजन्मकर्मभिर्निरूपितव्ये। तब तस्य साक्षिणः मनोवचोभ्यामनुमेय वर्त्मनो देवक्रियायां प्रतियन्त्यथापि हि शृण्वन् गृह्णन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु जस्त्वच्चरणार बिन्दयोराविष्टचेता न भवाय कल्पते। दिष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तव जन्मनेसितुः। दिष्ट्यांकितां त्वत्पदकैः सुशोभनैर्द्रक्ष्याम गां च तवानुकम्पितां न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे। भवो निरोधः स्थितिरप्यविद्यया कृता यतस्त्वज्जभयाश्रयात्मनि मत्स्यास्वकच्छपनृशृङ्गवराह हंस राजन्य विप्रविबुधेषु कृतावतारः। त्वं पाशिनस्त्रिभुवनं च जथाधुनेश भारं भुवो हर जदुत्तमवन्दनं ते। दिष्ट्याम्बते कुक्षिगतः परः पुमानंसेन साक्षात् भगवान् भवाय नमा भूद्भयं भोजपतिर्मुमूर्षोर्गुप्तार्जदूनां धविता तवात्मजः।
श्रीशुकोवाच इत्यभिष्टूय पुरुषं जदरूपमनिदं यथा ब्रह्मेशानो पुरोधाय देवा प्रतिययुर्दिवम् इति। जय जय श्रीमद् भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गर्भगत विष्णुर्ब्रह्मादिकृत स्तुतिर्नाम द्वितीयं श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुकोवाच अथ सर्वगुणोपेतः कालः परमशोभनः जर्ह्येवा जनजन्मक्षं सान्त्रक्षग्रहतारकं दिशः प्रसीदुर्गगनं निर्मलोडुगनोदयं मही मंगलभूयिष्ठ पुरग्राम व्रजाकरा नद्यः प्रसन्न सलिला ह्रदा जलरुहस्त्रियः द्विजालिकुलसन्नादस्तवका वनराजयः भवो वायु सुखस्पर्श पुण्यगन्धवः शुचि अग्नयश्च दुजातीनां शान्तास्तत समिन्धत मनांस्यासन् प्रसन्नानि साधूनाम् असुरद्रुहां जायमाने जने तस्मिन् नेदुर्दुन्दुभयो दिवि जगो किन्नर गंधर्वा तुष्टभो सिद्धचारणा विद्याधर्जस नृतुरप्सरोभिः समं तदा मुमुचुर्मुनियो देवा सुमनांसि मुदान्विता मन्दं मन्दं जलधरा जगर्जुरनुसागरं निशीथे तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णु सर्वगुहाशया आविरासीद् यथा प्राच्यां दिशिन्दुरेव पुष्कलः तमद्भुजं बालकमम्बुजक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गलसौभिकौस्तुभं पीताम्बरं सान्द्रपयोदशौभगं महार्हवैदूर्यकिरीटकुण्डलत्वषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चङ्गदकङ्कणादिभिर्विरोचमानं वसुदैव ऐक्षत् स विस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोस्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ दवधार्य पूरुषं परं नताङ्गः कृतधिः कृताञ्जलिः सर्वोचिषा भारतसूतिका गृहं विरोचयन्तं गतभिः प्रभाववित्। वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृते परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनुत्वं ह्यप्रविष्टैव भाव्यसे जथे मे विकृता भावा तथा ते विकृतैः सह नानावीर्जा पृथग्भूता विराजं जनयन्ति सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वान् न तेषामिह सम्भव एवं भवान् बुद्ध्यनुमेय लक्षणैर्ग्राह्ये गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुना य आत्मनो दृश्यगुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः भिन्नानुवादं न च तन्मनीषितं सम्यक् जतस्त्यक्तमुपाददत् पुमान् तत्त्वस्य जन्मस्थिति संयमान् विभो वदत्यनीहादगुणादविक्रिया त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तं सा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषुर्गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्य संज्ञा सुरकोटियूथपैर्निर्विह्यमाना निहनिष्यसे चमु अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वाग्रजांस्ते न्यबधित सुरेश्वर सतेवतारं पुरुषैः समर्पितं श्रुत्वा धुनैवाभिसरत्युधायुधा। श्रीशुकोवाच अथैनमात्वजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता देवक्योवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञा जोऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टा माहुश्चेष्टते जेन विश्वं निमेषादिर्वत्सरान्तो महीयांस्तं त्वयसानं क्षेमधाम प्रपद्ये मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्य गच्छत् त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः सेते मृत्युरस्मादपैति स्वत्वं घोरा दुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्य वित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृशिष्ठा जन्मते मज्जसो पापो मा विद्यान् मधुसूदन समुद्विजे भवद्धेतो कंसादह मधीरधि उपसंहर विश्वात्मन्नदो रूपमलौकिकं शंखचक्र गदा पद्मश्रियाजुष्टं चतुर्भुजं विश्वं जदे तत्स्वतनो निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भूदहो निर्लोकस्य विडम्बनं हि तत्। श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूपृष्णे स्वायं भुवे सति तदायं सुतपानाम प्रजापतिरकल्मष युवां वै ब्रह्मणादिष्टो प्रजासर्गे यदा ततः सन्नियम्येन्द्रियग्रामं ते पाथे परमं तपः
वर्षपाता तपहिम घर्म काल गुणा ननु सहमानो श्वासरोध विनिर्धूत मनोमलो शीर्णपर्णा नीलाहारा उपशांतेन चेतसा मत्तः कामान अभिप्सन्तो मदाराधनमीहतो एवं वाम तप्यतोस्तीव्रं तपः परम दुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनो तदा वाम परितुष्टोऽहम् अमुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुराशं वरदराट् युवयोः कामदित्सया व्रियताम्बर इत्युक्ते मादृशो वामृतः सुतः अजुष्टग्राम्य विषया वनपत्यो च दम्पती न वभ्राथेपवर्गं मे मोहितो मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोजान् भुञ्जाथां युवां प्राप्त मनोरथो अदृष्ट्वान्यतमं लोके शीलोदार्जगुणैः समम् अहं सुतो वाम भवं कृष्णे गर्भ इति श्रुतः तयोर्वां पुनरेवाह मदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाथ वां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति एतत् मां दर्शितं रूपं स्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत चिन्तयन्तो कृतस्नेहो जास्येथे मद्गतिं परां शिशुकोवाच इत्युक्त्वा सिद्धरिस्तुष्णीं भगवानात्ममायया पित्रो सम्पश्यतो सद्यो बभूव प्राकृतः शिशु ततश्च शौरिर्भगवत्प्रचोदितः श्रुतं समादाय स सूतिकागृहात् यदा बहिर्गन्तुमीयेष तर्ह्यजा या योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्थेषु पौरेष्वपि सहित स्वथ द्वारस्तु सर्वाः पिहिता दुरत्यया बृहत् कपाटा यस कील श्रृंखले ताः कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवे ववर्ष पर्जन्य उपांशु गर्जितः शेषोन्वगाद्वारि निवारयन् फणैः मघोनि वर्षत्यसकृत यमानुजा गंभीर तो योग जबोर्मि फेनीला भयानका वर्त सताकुला नदी मार्गम ददो सिंधुरिव स्त्रियः पते नंदव्रजम सौरिरूपेत्य तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुतं यशोदा सैने निधाय तत्सुतामुपादाय पुनर्गृहानगात् देवक्या सैन्यस्य वसुदेवोऽथ दारिकां प्रतिमुच्य पदोलोहमास्ते पूर्ववदावृतः यशोदानन्दपत्नी च जातं परमबुध्यत न तल्लिंगम परिश्रांता निद्रयापगत स्मृति। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्ण जन्मनि तृतीयां श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव। प्रसीद पुरुषोत्तमा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा नितस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पये।